लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवानन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादिति जोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो यतानि वस्तेन बलं वपुंषि लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवानन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादिति जोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं दमीढ्यमनघं च देवं
ग्राह्यं नतोऽहं हरिमीशितारं येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो यतानिवस्तेन बलं वपुंषि। लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्द्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो यतानिवस्तेन बलं वपुंषि। लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्द्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं
लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो यतानि वस्तेन बलं वपुंषि लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो यतानि वस्तेन बलं वपुंषि लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम्
अनादिमध्यो भगवानन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादिति जोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो यतानि वस्तेन बलं वपुंषि लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवानन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादिति जोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारम्
देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो यता निवस्तेन बलं वपुंषि। लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्द्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो यता निवस्तेन बलं वपुंषि। लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्द्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं
न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो यतानिवस्तेन बलं वपुंषि। लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्द्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यम् न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो यतानिवस्तेन बलं वपुंषि। लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्द्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः
यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं। भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं। न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं। रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य। स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या। शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं। येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं। शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम्। अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं। देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः। सुरेन्द्रमातुर्जठरं प्रविष्टो यतानि वस्तेन बलं वपुंषि। लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः। परावराणां परमः परापरसतां गतिः प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः। स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः। त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः। न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः। यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं। भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यम्। न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं। रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य। स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या। शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं। येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं। शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम्। अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं। देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः। सुरेन्द्रमातुर्जठरं प्रविष्टो यतानि वस्तेन बलं वपुंषि। लोमहर्षण उवाच देवदेवो जगद्योनिरयो निर्जगदादिजः अनादिरादिर्विश्वस्य वरेण्यो वरदो हरिः। परावराणां परमः परापरसतां गतिः
प्रभुः प्रमाणं मानानां सप्तलोकगुरोर्गुरुः स्थितिं कर्तुं जगन्नाथं शोचिन्त्यो गर्भतां गतः प्रभुः प्रभूणां परमः पराणाम् अनादिमध्यो भगवाननन्तः त्रैलोक्यमंशेन सनाथमेकः कर्तुं महात्मादितिजोऽवतीर्णः न यस्य रुद्रा न च पद्मयोनिर्नेन्द्रो न सूर्येन्दुमरीचिमिश्राः जानन्ति दैत्याधिपयत्स्वरूपं स वासुदेवः कलयावतीर्णः यमक्षरं वेदविदो वदन्ति विशन्ति यं ज्ञानविधूतपापाः यस्मिन् प्रविष्टा न पुनर्भवन्ति तं वासुदेवं प्रणमामि देवं भूतान्यशेषाणि यतो भवन्ति यथोर्मयस्तोयनिधेरजस्रं लयं च यस्मिन् प्रलये प्रयान्ति तं वासुदेवं प्रणतोऽस्म्यचिन्त्यं न यस्य रूपं न बलं प्रभावो न च प्रतापः परमस्य पुंसः विज्ञायते सर्वपितामहाद्यैस्तं वासुदेवं प्रणमामि नित्यं रूपस्य चक्षुर्ग्रहणे त्वगेशा स्पर्शगृहीत्रीरसनारसस्य घ्राणं च गन्धग्रहणे नियुक्तं न घ्राणचक्षुः श्रवणादितस्य स्वयं प्रकाशः परमार्थतो यः सर्वेश्वरो वेदितव्यः स युक्त्या शक्यं दमीढ्यमनघं च देवं ग्राह्यं नतोऽहं हरिमीशितारं येनैकदंष्ट्रेण समुद्धृतेयं धराचलाधारयतीह सर्वं शेते ग्रसीत्वा सकलं जगद्यस्तमीड्यमीशं प्रणतोऽस्मि विष्णुम् अंशावतीर्णेन च येन गर्भे यतानि तेजांसि महासुराणां नमामि तं देवमनन्तमीशम् अशेषसंसारतरोः कुठारं देवो जगद्यो निरयं महात्मा स षोडशांशेन महासुरेन्द्राः सुरेन्द्रमातुर्जठरं प्रविष्टो यतानि वस्तेन बलं वपुंषि।